नीलाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रारम्भे च निर्गुणैर्महर्षितो यदा प्रकरणे गुरोश्च हलः इति सूत्रपर्यन्तम् अस्माभिः चर्चा कृता। गुरोश्च हलः इति सूत्रे अस्माभिः दृष्टं तत्र विषयः एवं चलति, अप्रत्ययस्य विषयः भवति। धातोः अप्रत्ययः, तस्मात् धातोः हलन्त धातुः, हलन्त धातोः भावार्थे स्त्रीत्वविवक्षायाम् अप्रत्ययः भवति इति उक्तम्। तत्र गुरुमतः हलन्तात् इति विशेषणम्, अर्थात् तस्मिन् धातौ कश्चन गुरुवर्णः अपि भवेत्। तर्हि गुरुमतः हलन्तात् स्त्रियाम् अकारः स्यात् इति शब्दाः सुपरिचिताः शब्दाः ईहा ऊहा इत्यादिकं तद्वयं दृष्टवन्तः। अन्तिमदिवसे अस्माकं गतवर्गे ईह चेष्टायाम् इति धातु, ईह चेष्टायाम् इति धातोः ईह इत्यत्र गुरुमान् अस्ति, ई इति गुरुवर्णः अस्ति, हकारः ईह इति अस्ति, हलन्त धातुः अस्ति। तर्हि ईह धातोः अप्रत्ययः टापु प्रत्ययः च भूत्वा ईहा इति। एवमेवम् ऊह वितर्के इति धातु, ऊह वितर्के इति धातोः ऊहा इति रूपमस्ति। पदप्रयोजनं प्रतिपादितं तत्र। गुरोः किम् इति प्रश्नः पृष्टः, तस्य उत्तरम् उक्तं गुरुवर्णः यत्र नास्ति यस्मिन् धातौ तद् हलन्तमस्ति चेदपि तत्र अप्रत्ययः न भवति, तत्र स्त्रियां तिन् इति तिन् प्रत्ययः भवति इति उक्तं। तत्रापि तस्य उदाहरणम् उक्तं, भक्तिः इति उदाहरणम् उक्तं। भक्तिः इत्यत्र भज धातुः अस्ति, धातु हलन्त धातुः अस्ति, परन्तु किं नास्ति, हलन्त धातुः अस्ति परन्तु तस्य गुरुमान् वर्णः तस्मिन् नास्ति। गुरुमान् वर्णः तस्मिन् नास्ति इति कृत्वा तत्र किं भवति, तत्र अनेन सूत्रेण तत्र अप्रत्ययः न भवति, अप्रत्ययः न भवति इति उक्तं तत्र। तस्मात् तिन् प्रत्यये भक्तिः इति तत्र रूपं भवति इति उक्तं तत्र। एतत् सर्वम् अस्माभिः अन्तिम गतवर्गे अस्माभिः चर्चिताः विषयाः सन्ति एते। तदनन्तरं हलन्त धातोः इति किमर्थं पृष्टम् इति अपि उक्तं। हलन्त विषये तत्र प्रतिपादितं, हलन्त विषये उक्तं यथा नीतिः इति धातु, नीतिः इति रूपं, नीतिः इति रूपं तत्र नीतिः इति शब्दः अस्ति। नीतिः इति शब्दः नीञ्यप्रापणे इति धातोः भवति, नीञ्यप्रापणे इति धातोः भवति। तत्र नीञ धातु तत्र हलः इति किं नीञ धातु नी तत्र नी इति गुरुमान् वर्णः अस्ति, परन्तु हलन्त धातुः नास्ति, हलन्त धातुत्वं हलन्तत्वं नास्ति, अत्र एकमस्ति। अर्थात् अत्र नियम तत्र निमित्तद्वयं प्रतिपादितमस्ति, एकं तु हलन्तत्वम् अपरत्वं गुरुमत्वम्। अत्र गुरु अस्ति, गुरुवर्णः अस्ति, नी इति गुरुवर्णः अस्ति, परन्तु किं नास्ति, तत्र हलन्तत्वं नास्ति। तस्मात् तत्रापि किं न भवति, अप्रत्ययः न भवति, तत्रापि स्त्रियां तिन् इति तिन् प्रत्ययः भवति। नीतिः इति शब्दः एतत् सर्वम् अस्माभिः चर्चितम्। आप्तिः इति पर्यन्तम् अस्माभिः निष्ठायां सेट इति वक्तव्यम् इति उक्तम्। अर्थात् यत्र यस्मात् धातोः निष्ठा प्रत्यये सति इट्टागमः भवति तेभ्यः धातुभ्यः अयं नियमः इति अस्माभिः चर्चितम्। अर्थात यस्मिन् धातौ यस्मात् धातोः निष्ठा प्रत्यये कृते अर्थात क्तप्रत्ययः वा क्तवतु प्रत्ययः यत्र भवति, अनन्तरं तत्र इटागमः भवति, सेट् धातवः इति उच्यन्ते, इटागमः भवन्ति,
तेभ्यः धातुभ्यः तादृशेभ्यः गुरुमतः हलन्तेभ्यः धातुभ्यः एवं भवति इति आचार्यः नियमं परिष्करोति वार्तिककारः। तदाधारेण यत्र यत्र गुरुमान् वर्णः हलन्तः अस्ति तत्र न भवति। तत्र एतदपि द्रष्टव्यं भवति, निष्ठाप्रत्यये परे तत् सेट् भवति वा न वा इत्यपि द्रष्टव्यं भवति। तस्मादेव तत्र आप्लु व्याप्तौ इति धातु, आप्लु व्याप्तौ इति धातोः तेन कारणेन किं भवति, तत्र आप्ल इति धातुः अस्ति। आप्ल इति आदि गुरुमान् अस्ति, हलन्तमपि अस्ति। आप इति हलन्त धातुः अस्ति, परन्तु तत्र निष्ठायां सेट् न, निष्ठायां सेट् न, तस्य निष्ठाप्रत्यये परे इटागमः न भवति। तस्मात् तत्र किं न भवति, अप्रत्ययः न भवति इति उक्तम्। आप्तिः इति रूपं भवति। पुनः अपि आचार्यः निगृहीतः, निगृहीतिः, निपठितिः इति रूपद्वयं साधयति। तत्र दीप्तिः इति रूपमपि साधयति। तत् कथमस्ति इति वयं पश्यामः। तत्र एकं सूत्रं स्मारयति आचार्यः। तत्र किं ति तु त्र त ध सि सु सरकसेषु च इति एकं सूत्रं। तत् सूत्रं वयं पश्यामः 3163। एतत् सूत्रम् अहं पश्यामि, वयं दृष्टवन्तः वा इति मम संशयः अस्ति। एकवारं तत् पश्यामः। इदं सूत्रं भवन्तः द्रष्टुं शक्नुवन्ति। एवमस्ति सूत्रं। पुनस्मारणाय आनुषङ्गिकं सूत्रम् एकवारं पुनः स्मारयति। पश्यतु अत्र ति तु त्र त थ सि सु सरकेसेषु सप् इति च इति। अत्र पश्यतु त्रि तु त्र त थ सि सु सर क स इत्येतेषु कृत्सु इडागमः न भवति। इडागम निषेध सूत्रमस्ति। कदा कदा एते एतादृश कृत् प्रत्ययाः परे भवन्ति चेत् ति इति अन्ते भवति, तु इति भवति, तवतु, त्र इति भवति, त इति भवति, थ सि सु सर क स इत्येतेषु। अत्र तु पश्यन्तु भवन्तः। तर्हि अत्र एतत् सर्वं कृत्सु इडागमो न भवति। अत्र इडागम निषेध सूत्रमस्ति एतत् एतेभ्यः परेभ्यः इति तत्र उक्तमस्ति। अत्र इडागमः न भवति इति। तवतु अत्र अस्ति। किमर्थम् अत्र तु अस्ति? अर्थात् एते इत्येतेषु कृत्सु इडागमः न भवति इति तत्र उक्तमस्ति। इडागम निषेध सूत्रमस्ति एतत्। कुत्रचित् इडागमः न भवति इति उक्तं। तत्र एवमस्ति। तत्र सेट् धातुभ्यः सेट् यदा इडागमः येभ्यः धातुभ्यः भवति तेभ्यः धातुभ्यः एव तत्र किं भवति इति उक्तम्, अप्रत्ययः भवति इति उक्तम्। यस्माद् इडागमः न भवति तेभ्यः धातुभ्यः अप्रत्ययः न भवति इत्यपि उक्तम्। तर्हि इडागम निषेधः यत्र भवति तस्मादपि किं न भवति, अप्रत्ययः न भवति, तिन् प्रत्ययः भवति इति एतस्य कथनस्य आशयः। तत्र तस्मात् किं भवति इत्युक्ते, यदा उदाहरणाय दीप इति धातु, दीप धातु, दीपी दीप्तौ इति धातु अस्ति। दीपी दीप्तौ इति धातोः निष्ठाप्रत्यये परे इट् निषेधः भवति। दीप धातु अस्ति। वस्तुतः तत्र अप्रत्ययः भवितुम् अर्हति। किमर्थम् अर्हति इत्युक्ते, अत्र पश्यतु, अत्र दी इति अस्ति, अनन्तरं प इति अस्ति, हलन्त धातु अस्ति, अनन्तरं तत्र गुरुमान् वर्णः अपि अस्ति। दी इति ईकारः गुरुवर्णः। एतद् द्वयमस्ति।
इत्युक्ते तत्र अप्रत्ययस्य निमित्तम् अस्ति। इ इति दीर्घः, गुरु, पकारः हल्, तर्हि हलन्तधातु तत्र अप्रत्ययः भवितुम् अर्हति अनेन सूत्रेण, गुरोश्च हलः इति सूत्रेण। परन्तु इदानीं वार्तिककारस्य कथनं किम् अभवत्? यत्र निष्ठाप्रत्ययः परे भवति तत्र इडागमः भवति तादृशः धातुः इति उक्तम्। तर्हि अत्र इडागमः भवति परन्तु तस्य निषेधः अस्ति, अत्र इट् निषेधः अस्ति। तदेव त्रि ति तु त्र इति उक्तम्। अत्र इट् निषेधः अस्ति, अर्थात् इडागमः न भवति। अत्र इडागमः न भवति इति कृत्वा अर्थात् ति तु त्र इत्यादि सूत्रेण तत्र इडागमः न भवति इति कृत्वा तत्र किं भवति? नेट् अस्ति। इदानीं तत् सेट् नास्ति। यत्र इडागमः भवति तत् सेट् इत्युच्यते। तदा इट् विषये त्रिधा टेक्निकल पारिभाषिक शब्दाः भवन्ति। यत्र इडागमः भवति तत् सेट् इत्युच्यते, यत्र इडागमः न भवति तत् नेट् इत्युच्यते, यत्र विकल्पेन इडागमः भवति तत् वेट् इत्युच्यते। तर्हि एवं त्रिधा तत्र पारिभाषिक शब्दाः सन्ति। किं किमस्ति? सेट् इति उच्यते, यत्र इडागमः भवति ते सेट् धातवः, यत्र इडागमः न भवति ते नेट् धातवः इति उच्यन्ते। यत्र इडागमः विकल्पेन भवति तद् वेट् इति उच्यते। यदा भवन्तः किञ्चित् एतं धातुसम्बन्धी पुस्तकानि ग्रन्थान् पश्यन्ति तत्र एवमेवं लिखितं स्यात्, सेट् नेट् अनन्तरं वेट् इति, तस्य एवं तस्य विवरणम् अस्ति। तर्हि एतदस्माभिः स्मर्तव्यमस्ति अस्मिन् सन्दर्भे इति कथनस्य आशयः। तर्हि वयम् अग्रे गच्छामः। तर्हि अत्र दीपधातु नेट् अस्ति। दीपधातु नेट् अस्ति इति कृत्वा तत्र किं भवति? तस्मात् पुनः अकार अप्रत्ययः न भवति, तस्मात् तिन् प्रत्ययः भवति। तिन् प्रत्ययः भवति, तस्मादेव अयं शब्दः एवं निष्पद्यते, दीप्तिः इति निष्पद्यते। यदि दीपधातोः ति प्रत्ययः भवति दीप्ति इति दीप्तिः इति तत्र निष्पत्तिः भवति इति कथनस्य आशयः। तदेव तत्र वक्तव्यमासीत्। अत्र एतद् वक्तव्यमासीत्। पश्यतु, अत्र ति तु त्र इति न इट् तत्र दीप्तिः इति अस्ति। ति तु त्रेषु अग्रहादीनाम् इति वाच्यम् इत्यपि एकं वार्तिकमस्ति। अर्थात् ग्रहादि केचन धातवः भवन्ति, तस्य पुनः यदा इदानीं किम् उक्तम्? एतद् ति तु त्र इत्यादि सूत्रेण इट् निषेधः कृतः। अत्र एवं वार्तिकमस्ति, ति तु त्र इत्यादीनाम् इट् निषेधः अग्रहादीनां भवति इति। अतः ग्रहादि धातून् त्यक्त्वा भवति इति उक्तं। तत्रापि पुनः तस्य अपवादः, अर्थात् तत्र पुनः एतत् करोति आचार्यः वदति अग्रहादीनाम् इति वाच्यम् इति आचार्यः कथयति। अग्रहीतानां ग्रह आदि धातून् त्यक्त्वा इति तत्र कथयति। ग्रह आदि धातून् त्यक्त्वा नेट् वक्तव्यम् इत्युक्ते ग्रह आदि धातूनां प्रयोगे किं भवति? नेट् भवति। नेट् तत्र ति तु त्रेषु अग्रहादीनाम् इति वाच्यम् इति। इत्युक्ते तस्य आशयः ति तु त्र इत्येषाम् इट् निषेधः तद् ग्रहादि धातूनां परे ग्रहादि धातु विषयान् त्यक्त्वा इति तस्य आशयः। अग्रहादीनाम् इति वाच्यम् इति अस्ति। अग्रहादीनाम् इति वाच्यम्। अग्रहादीनाम् इति वाच्यम् इत्यनेन किं भवति इत्युक्ते ग्रह उपादाने इति धातु भवति। ग्रह उपादाने इति धातु, तत्र नि उपसर्गः। नि ग्रह इति तत्र तिन् प्रत्ययः भवितुम् अर्हति। तत्र स्त्रियां तिन् इति तिन् प्रत्ययः। आर्धधातुकस्य ड्वलादेः इति इडागमः प्राप्तुम् अर्हति। तस्य ति तु त्र त थ सि सु करकसेषु इति सूत्रेण निषेधः भवति। तस्य निषेधस्य किं भवति? ति तु त्रेषु अग्रहादीनाम् इति वाच्यम् इति ग्रहधातोः
अनिषेधः भवति इत्युक्ते इट् भवति तर्हि निग्रह इति इति भवति तर्हि एवं तदनन्तरं सम्प्रसारणादिकं भूत्वा निगृह्य इति भवति तदा निगृहीत प्रक्रियाम् अहं दर्शयामि अत्र यथा एवमस्ति ग्रहादिधातूनामेव एतद् भवति खलु नि इति भवति तदनन्तरं धातुं पश्यामः ग्रह उपादाने इति तत्र ग्रह धातु अत्र एतेन सूत्रेण सह कोऽपि सम्बन्धः नास्ति इडागम विषयः अस्ति यत्र ग्रहादिधातवः भवन्ति तत्र तु इडागमः भवति इति कथनस्य आशयः एतेन गुरोश्च हलः इति सूत्रेण सह एतस्य कोऽपि सम्बन्धः नास्ति आनुषङ्गिकः विषयः यदा अत्र आगतम् इति कृत्वा आचार्यः एतं विषयं तत्र उपस्थापितवान् इति आशयः अत्र वस्तुतः पूर्वसूत्रेण सह एतस्य अप्रत्ययेन सह कोऽपि सम्बन्धः नास्ति कारणम् अत्र तु गुरुविषयः तु नास्ति एव तत्र पश्यतु ग्रह इति तिन् प्रत्ययः भवति एवं पश्यतु निग्रहति इति अस्ति ति इति प्रत्ययः परे अस्ति कृत् प्रत्ययः ति तिन् इति प्रत्ययः तर्हि तत्र आर्धधातुकस्य इड्वलादेः इति इडागमः भवितुम् अर्हति आर्धधातुकप्रत्ययः आर्धधातुकस्य इड्वलादेः इति इडागमः भवितुम् अर्हति परन्तु ति इत्यादि कृत्प्रत्यये परे इडागम निषेधः अस्ति तदेव पूर्वसूत्रेण अस्माभिः आनुषङ्गिकं सूत्रम् अस्माभिः दृष्टम् इट् निषेधः आचार्यः तत्र वार्तिकं दर्शयति यत्र ग्रहादिधातवः भवन्ति तस्मात् परे यदि ति तु त्र इत्यादि भवन्ति चेत् इट् निषेधः नास्ति इति एतस्य वार्तिकस्य अर्थः किम् इट् निषेधः नास्ति तर्हि इदानीं पश्यतु आर्धधातुकस्य इड्वलादेः इति इडागमः तत्र तस्य पुनः ति तु त्र इत्यादि सूत्रेण इट् निषेधः तस्य निषेधस्य पुनः ति तु त्रेष्वग्रहादीनाम् इति वाच्यम् इति वार्तिकेन पुनः निषेधः इत्युक्ते इट् भवति इत्यर्थः प्रथमम् इट् भवति तदनन्तरम् इट् निषेधः तदनन्तरम् इट् निषेधस्य निषेधः इत्युक्ते इट् भवति इत्यर्थः तर्हि इट् भवति चेत् किं भवति नि ग्र इट्टागमः अनन्तरं ति इति भवति एवं भवति निग्रह इति भवति निग्रह इति भवति इति स्थिते तत्र किं भवति तत्र रेफः अस्ति ग्रह इत्यस्य रेफः तस्य रेफस्य ग्रहिज्यावयिव्यति इति सूत्रेण तत्र वयम् एतत् सूत्रम् इतः पूर्वं दृष्टवन्तः सम्प्रसारणविधायकं सूत्रं तेन सूत्रेण सम्प्रसारणं भवति चेत् नि गृ इति भवति गृ आ अ इ अनन्तरं ति इति भवति पश्यतु सम्प्रसारणाच्च इति सूत्रेण पूर्वरूप एकादेशः तेन नि गृ ह इति इति भवति निगृहीति इति भवति निगृहीति इति भवति अत्र यः इकारः भवति तत्र एकं सूत्रमस्ति ग्रहो अलिटि दीर्घः इति ग्रहो अलिटि दीर्घः इति सूत्रेण किं भवति नि ग्र ह इ इत्यस्य दीर्घः भवति एवं भवति एवं मिलित्वा किं भवति निगृहीति इति भवति निगृहीति इति शब्दः भवति एवं भवति तस्मात् सुप्रत्यये रुत्वे विसर्गे निगृहीतिः इति शब्दः व्युत्पद्यते तदेव आचार्यः किञ्चित् आनुषङ्गिकः विषयः अत्र चर्चार्थम् आगतम् एतत् सर्वं तत्र अस्ति निगृहीतिरिति इति ग्रहो अलिटि इति दीर्घः ग्रहिज्या इति सम्प्रसारणं
निगृहीतिः उपस्निहितिः ग्रहादयो भाष्ये स्थिताः। तर्हि ग्रहादयः धातवः के सन्ति इति प्रश्नः भवति। केऽपि ग्रहादयः इति उक्तं। तर्हि के ग्रहादयः धातवः, अन्ये धातवः के इति चेत् तत्र उक्तमस्ति स्निह धातुः अस्ति, कुप धातुः अस्ति, पठ धातुः अस्ति इति ग्रहादयः भाष्ये स्थिताः। महाभाष्ये के शब्दाः एते? निगृहीतः, उपस्निहितः, उपस्निहितः, निकुपितः, निपठितिः, निपठितिः, उपस्निहितिः, निकुपितिः इति रूपाणि भाष्ये स्थिताः इति उक्तं। कारण ग्रहादि इति आदिशब्देन के शब्दाः, के धातवः तत्र विवक्षिताः। अग्रहादीनाम् इति उक्तं वार्तिके, अग्रहादीनाम् इति वाच्यम्। अग्रह आदि, ग्रह आदि इत्युक्ते के धातवः? अन्ये ग्रह धातु केवलम् एक धातुः न, इतोपि धातवः सन्ति। के धातवः इति महाभाष्ये तस्मिन् विषये उक्तं। स्निह धातुः अपि अस्ति तस्मिन्, तत्रापि इडागमः भवति। कुप धातुः अस्ति, तत्रापि इडागमः भवति। पठ धातुः अस्ति, तत्रापि इडागमः भवति। तर्हि निगृहीतिः, उपस्निहितिः, निकुपितिः, निपठितिः इति ग्रहादयः भाष्ये स्थिताः इति तत्र अस्माभिः द्रष्टव्यमस्ति। एतावत्पर्यन्तं तस्य विवरणम् अस्माभिः दृष्टं। तत्र एतावदस्ति तस्य विवरणम्। तत्र वयम् अग्रे गच्छामः। एतावत् यदा एतस्य सूत्रस्य किञ्चित् विवरणं यदा पूर्णं करणीयमासीत् तदिदानीं सः विषयः इदानीम् अत्र समाप्तः। इदानीं वयम् अग्रे गन्तुं शक्नुमः। अग्रिमः विषयः, तत्र अग्रिमं सूत्रं षिद्भिदादिभ्यो अङ् इति अग्रिमं सूत्रं। षिद्भिदादिभ्यो अङ् इति अस्ति, अग्रिमं सूत्रमस्ति। वयं पश्यामः किमस्ति तत्र इति। षिद्भिदादिभ्यो अङ् इति अस्ति सूत्रम्। तत्र एवमस्ति, षिद्भिदादि इति विवरणमस्ति। षिद्भिदादि, षिद्भिदादि इत्युक्ते तत्र यदा षकारः इत्त यस्य, षकारः इत्त यस्य इति, ष इत्यस्य स षित्। अनन्तरं भिद आदिः येषां ते इति भिदादयः। किं किमस्ति? ष इत्त यस्य सः इति षित्, भिद आदिः येषां ते इति भिदादयः। उभयत्रापि बहुव्रीहि समासः। षिद्भ्यः भिदादिभ्यश्च स्त्रियाम् अङ् इति तत्र सूत्रस्य अर्थः। एवमस्ति तत्र एतत् क्षणं पश्यतु। अत्र षित् भिदादिभ्यः इति पञ्चमी बहुवचनम्, अङ् इति प्रथमा एकवचनं, कृत् इति अनुवर्तते। अन्य अधिकाराः ते सर्वं पूर्ववत्, यदा प्रत्ययः परश्च आद्युदात्तश्च धातोः भावे अकर्तरिचकारके संज्ञायाम् इत्यादि यथा पूर्वं तत्र भवति। षिद्भ्यः भिदादिभ्यश्च स्त्रियाम् अङ् प्रत्ययः भवति इति सूत्रार्थः। भिदादि गणपठित धातवः सन्ति। तत्र केचन धातवः भिदादि गणः इति अस्ति। भिदिर्विदारणे, चितिर्द्वैधीकरणे, वितज्ञाने, क्षिपप्रेरणे, तत्र गुः संवरणे इत्यादि इत्यादि तत्र भवन्तः भिदादि गणं द्रष्टुं शक्नुवन्ति। भिदादि गणः अस्ति धातूनां,
तत्र भवन्तः एते सर्वे धातवः तत्र भवन्ति द्रष्टुमर्हन्ति। ततः भिदादिभ्यो इति एतत् सूत्रं तत्र गणपाठं प्रति गत्वा भवन्तः पश्यन्ति, तत्र भिदादिगणः दृश्यते। एकक्षणम्। पश्यतु, अत्र एतदस्ति गणपाठ, एषः अस्ति गणपाठः। एतद् भवन्तः द्रष्टुं शक्नुवन्ति। भिदादि इति भिदा विदारणे छिता द्वितीकरणे विदा क्षिपा अनन्तरम् एतत् सर्वं तत्र दृश्यते। एतत् सर्वम् एतदेव अत्र इदानीं चर्चायाम् आयाति, वयं तत्र पश्यामः। तत्र पश्यतु, छिता एतेभ्यः धातुभ्यः गणपठितेषु भिदादिषु निष्कृष्य प्रकृतयः गृह्यन्ते इति अस्ति तत्र विवरणम्। इत्युक्ते तस्य आशयः एवमस्ति, षित्तधातवः षकारः इत् भवति तेभ्यः यदा झृष झृष इत्यादि धातवः भवन्ति तर्हि षकारः इत् भवति, तादृशधातवः। तदनन्तरं भिदादिगणपठितधातवः, भिदादिगणपठितधातवः एवं षित्तधातवः भिदादिगणपठितधातुभ्यः च स्त्रीत्वविवक्षायां स्त्रीत्वविशिष्टभावे अर्थे, स्त्रीत्वविशिष्टभावे अर्थे किं भवति, अङ् प्रत्ययः भवति इति उक्तम्। अङ् प्रत्यय विधायकं सूत्रमेतत्। अङ् प्रत्ययः भवति षिद्भ्यः भिदादिभ्यः स्त्रियाम् अङ् प्रत्ययः भवति इत्याशयः। स्त्रीत्वविशिष्टभावार्थे इति तस्य आशयः। स्त्रीत्वविशिष्टभावार्थे भवति इति तस्य आशयः। तत्र वयम् इदानीम् एकैकं शब्दं तत्र पश्यामः। एतत् पश्यतु, प्रथमम् उदाहरणमस्ति, तत्र जृष धातुः अस्ति। जृष धातुः अस्ति, प्रथमम् उदाहरणं तत्र दत्तम्। जृष धातु, जृष वयोहानौ इति धातुः अस्ति। जृष वयोहानौ इति धातुः। जृष वयोहानौ इति धातोः एकक्षणम्। एतद् धातुः अस्माभिः पूर्वं दृष्टम् इति अहं चिन्तयामि। वयोहानौ, पश्यतु, अत्र जृ जृ इति धातुः भवति। जृ इति धातुः जृष वयोहानौ इति अस्ति। अत्र मूलधातुः अस्ति जृष, जृष धातुः अस्ति। जृ धातु, जृ धातोः तत्र एवं भवति। अत्र पश्यतु, जृष इति धातुः अस्ति, मूलधातु। षकारः इत् अस्ति, तस्य षकारः इत् अस्ति इति कृत्वा अयं धातुः षित् अस्ति, षकारः इत् अस्ति। तस्मात् अनेन सूत्रेण अङ् प्रत्ययः भवति, अङ् प्रत्ययः भवति। तर्हि जृ आ इति भवति। तत्र एवं सूत्रमस्ति, तत्र अङ् प्रत्ययः भवति, जृ आ भवति। तत्र किं भवति, सार्वधातुक अर्थधातुकयोः इति गुणः भवितुमर्हति, परन्तु ङित् प्रत्ययः अस्ति परे। अङ् इति ङित् प्रत्ययः भवति। तेन कारणेन तत्र किङ् इति च इति सूत्रेण तत्र निषेधः भवति। किं, गुणनिषेधः भवति। कित् ङित् प्रत्यये परे किङ् इति च इति तत्र गुणनिषेधः भवति। अङ् प्रत्ययः अस्ति खलु, अयं प्रत्ययः कीदृशः अस्ति, अयं प्रत्ययः मूलतः एवमस्ति, ङित् अस्ति, ङित् अस्ति, ङित् अस्ति इति कृत्वा अत्र गुणः न भवति, गुणः न भवति। तस्मादेव एतस्य कृते एकं विशेषं सूत्रमस्ति, ऋदृशो अङि गुणः इति। ऋदृशो अङि गुणः इति तदेव भवतां तत्र पुस्तके दत्तमस्ति, ऋदृशो अङि गुणः इति। एतत् पश्यतु, पश्यतु, अत्र जृ इति भवति, जृष इति जरा इति भवति। अत्र पश्यामः वयं, यदा
ङित्वलक्षणं गुणनिषेधं बाधित्वा रदृशो अङि इति गुणः भवति। तत्र विशेषसूत्रेण अत्र गुणः भवति। रदृशो धातु अनन्तरं ऋकारान्त धातु दृश, यदा रदृशो अङि अङ् प्रत्यये परे तत्र गुणः भवति इति, तत्र गुणः पुनः गुणः विधीयते। तस्मात् किं भवति, र इत्यस्य गुणः भवति। गुणः भवति चेत् तत्र किं भवति, जर इति भवति, इति भवति, मिलित्वा जर इति भवति। तस्मात् टाप् प्रत्ययः भवति चेत् आ इति भवति, मिलित्वा पुनः सवर्णदीर्घः जरा इति भवति। सुप् प्रत्ययस्य लोपे जरा इति शब्दः भवति। जृ धातोः षिद्भिदादिभ्यो अङ् इति सूत्रेण अङ् प्रत्यये जरा इति शब्दः निष्पद्यते इत्यर्थः। तर्हि एकं रूपम्। एवमेवं तत्र भिदादिगणस्य शब्दाः अपि अस्माभिः द्रष्टव्याः। यदा विदारण एवायम् इति उक्तं, विदारण एवायम्, यदा भिदिर्विदारणे इत्यर्थे एव तत्र विदारणं नाम किमस्ति, ऊर्ध्वविदलनम् इत्यस्ति। अर्थात् यत्किमपि यदा विदारयति अर्थात् भिन्नं करोति, विश्लेषयति, यदि ऊर्ध्वविदलनम् इति अस्ति विदारणं। छेदः इति वयं जानीमः न, भेदः भिनत्ति इति वयं जानीमः। यदा विदारणं करोति इत्यर्थः, यदा एवमस्ति। तस्मिन्नेव अर्थे भितेः अङन्तम् इत्यर्थः, अन्यत्र नास्ति। केवलं भिद धातोः विदारणार्थे, अन्यत्र नास्ति। अन्यत्र तु भित्ति इत्यादि वाक्यशब्दाः भवन्ति। यदा भिद धातोः भिन्नं करोति इत्यर्थे यदा भित्तिः इति शब्दः अस्ति, भित्तिः इति दीवार, यदा वाल् इत्यर्थे भित्तिः, तत्र विदारणमर्थः नास्ति। यत्र विदलनं भवति तत्र भिता इति शब्दः भवति। विदलनं भवति, तत्र ऊर्ध्वं विदलनं भवति। यदा एकमस्ति तस्य विदारणं करोति तत्रैव किं भवति, अयम् अङ् प्रत्ययः भवति इत्यर्थः। अन्यत्र न भवति इति एतस्य आशयः। तदेव तत्र उक्तम्। अत्र जृष इति एकः शब्दः दत्तः अस्ति। तदनन्तरं पुनः इतोपि एकः शब्दः अस्ति, त्रपूष इति अस्ति। तस्य त्रपा इति शब्दः, तद्भवन्तः जानन्ति। त्रपूष इति लज्जायाम् इति, त्रपूष लज्जायाम् इति धातुः अस्ति। त्रपूष धातोः अर्थः अस्ति लज्जायां, तस्मादेव त्रपा इति शब्दः भवति। लज्जा इत्यर्थे त्रपा इति शब्दः। विदारण एवायम्, तर्हि तत्रापि एवमेवं भवति। भिद धातोः एवं भवति, भिद धातुः भवति। भिद धातोः अङ् प्रत्ययः, तत्र गुणः न भवति। भिद धातुः अङ् प्रत्ययः एवं भिद इति भवति। भिद इति भवति। तस्मात् टाप् प्रत्ययः सवर्णदीर्घे भिदा इति भवति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य लोपे भिदा एवं इति विदारणार्थे। यदि अन्यः अर्थः भवति, अन्येषु अर्थेषु तत्र अन्यः अर्थः भवति चेत् भिद धातोः तिङ् प्रत्ययः भवति। तत्र ति भवति चेत् चर्त्वं भूत्वा तत्र भित्ति इति शब्दः भवति, इति भवति, भित्तिः इति भवति। तत्र अङ् प्रत्ययः न भवति। केवलं विदारणार्थे अङ् प्रत्ययः भवति इत्यर्थः। विदारणार्थे अङ् प्रत्ययः भवति, अन्यत्र न भवति इति आशयः। तदनन्तरं पुनः वयम् अग्रे गच्छामः। तत्र सूत्रं प्रतिपादितं। इदानीम् अग्रिमम् उदाहरणं पश्यामः। अग्रिमम् उदाहरणमस्ति, एकक्षणं, भित्तिर्चिता इति अस्ति। चिता द्वैधीकरणे इति। चित् धातोः द्वैधीकरण, छितिर्द्वैधीकरणे इति, एतत् सर्वम् अस्मिन् गणे अस्ति। तद् गणः मया दर्शितः पूर्वं। तत्र पश्यतु, छिता द्वैधीकरण इति।
इदमपि वार्तिकं। यथा कथञ्चित् तिर्यग्गतिः वा इति पश्यतु, द्वैधीभावे एव छिदेत्यङन्तमित्यर्थः। चित्तिरित्यस्य विवरणं, चित्तिः छिद्रमिति तद् भिन्नं। यदा तत्र किमस्ति, छिद् छिद् छिदिरधातु, तस्मात् यत्र द्वैधीकरणम् इत्यर्थः भवति, तत्रैव अयम् अङ्प्रत्ययः भवति, अन्यत्र तु न भवति, अन्येषु अर्थेषु न भवति। तत्र चित्तिः छिद्रम् इत्यर्थे तत्र भवति। छिदा द्वैधीकरणं, यदा भिन्न घण्टं करोति इति द्वैधीकरणं। तस्मिन् अर्थे तत्र किं भवति, छिद् धातु, छिदिर इति अस्ति, छिद् इति तिष्ठति। तत्र किञ्चित् एकं विशिष्टमस्ति, पश्यतु। अत्र मूलधातुः अस्ति यदस्य, छिदिर् इति मूलधातुः अस्ति। मूलधातुः छिदिर् इति अस्ति। छिदिर् इति अस्ति। तत्र एवमस्ति, छिदिर इत्यत्र र इत्यस्य एतस्य लोपस्य विषये किञ्चित् एकः विशेषनियमः अस्ति। अर्थात् छिदिर इत्यत्र द्वैधीकरणे इत्यत्र इर इत्संज्ञा वाच्या इति एकं वार्तिकमस्ति। इर इत्संज्ञा वाच्या इति एकं वार्तिकमस्ति। तेन इर इत्यस्य अंशस्य अत्र इत्संज्ञा लोपः भवति। तदेकवारं लिखित्वा भवन्तः नोट् कुर्वन्तु। इर इत्संज्ञा वाच्या इति अस्ति। तेन तत्र इर इत्यस्य लोपः भवति। छिद् इति भवति, आ इति भवति, अन्य सर्वं यथा पूर्वं तत्र छिदा इति भवति। छिदा इति भवति, छिदा इति भवति, छिद छिद अनन्तरं पुनः आ इति, अन्य सर्वं यथा पूर्वं छिदा। अन्यत्र तु चित्तिः, छिद्रम् इत्यादि उदाहरणानि दत्तानि सन्ति। अन्यत्र तु एवं भवति। पश्यतु, अग्रिमः शब्दः गुहागिर्योषध्योः इति अस्ति। गुहागिर्योषध्योः इति एकं गणसूत्रमस्ति। तत्र गणे, भिदादिगणे अस्ति सः विषयः। भिदादिगणं वयं दृष्टवन्तः, तत्र इदं सूत्रमस्ति, गणसूत्रम् अस्ति। तत्र भिदादिगणे तत्र अस्ति। एतत् पश्यतु, गुहा गिर्योषध्योः इति अस्ति। अत्र एवमस्ति, तत्र एकं वार्तिकं, तस्य आशयः गणसूत्रमस्ति। गणसूत्रस्य आशयः एवमस्ति, यदा भिद्यान्त अन्तर्गतगणसूत्रं गिरि अनन्तरम् ओषधि, एतयोः अर्थयोः अङ् प्रत्ययः भवति। गुहा इति रूपं भवति इत्यर्थः। गुहधातोः गिरि इत्यर्थे, ओषधि इत्यर्थे च किं भवति, अङ् प्रत्ययः भूत्वा तत्र गुहा इति शब्दः भवति। अन्येषु अर्थेषु अङ् प्रत्ययः न भवति इति तस्य आशयः। गुहा, गुह धातु, गुहु संवरणे इति धातुः अस्ति। गुहु संवरणे इति धातु। गुहु संवरणे इति धातोः कयोः अर्थयोः, एकं तु गिरि इत्यर्थे, अपरं तु ओषधि इत्यर्थे अङ् प्रत्ययः भवति। गुहा इति शब्दः भवति, अन्यत्र न भवति। अन्यत्र तु किं भवति, गूढिः इति शब्दः भवति, अन्यत्र गूढिः इति शब्दः भवति। पश्यतु, अत्र गिरिः
एकदेशो गिरिशब्देन विवक्षितः। गिरेः एकदेशः। अत्र गिरिशब्दः गिरि इत्युक्ते अत्र किं कः अर्थः स्वीकरणीयः? गिरेः एकदेशः गिरिशब्देन विवक्षितः। गुहा इत्युक्ते गिरेः एकदेशः तु भवति खलु। गुहा इति गिरौ भवति, तर्हि गिरेः एकदेशः अस्ति गुहा। तस्मात् तत्र अयम् अर्थः तत्र सम्बध्यते, तस्य समन्वयः भवति। अत्र गिरिः गिरिः इत्युक्ते गिरेः एकदेशः गिरिशब्देन विवक्षितः इत्यर्थः। गुहाविषये गिरिशब्दस्य पर्वतस्य एकदेशः विवक्षितः इति। गुहा इत्युक्ते गुफा इत्यर्थः। तत्तु पर्वतस्य एकः भागः भवति। गुहा इति पर्वतस्य एकः भागः भवति इति तस्य आशयः। अन्यत्र गूढिः इति भवति। अन्यत्र गूढिः इति भवति। गुह धातु, गुह धातोः तिन् प्रत्ययः भवति। अन्यत्र तत्र ठ आदेशः इत्यादिकं भवति। तदनन्तरं तत्र गूढिः इति भवति। तत् भिन्नः एवम् अस्ति। तत्र तस्यापि प्रक्रियां दर्शयामि। एवमस्ति, किञ्चित् दीर्घमस्ति। गूह इति गूढी इत्यस्य कथं भवति? गूह स्त्रियां तिन् इति तिन् प्रत्ययः भवति। हकारस्य स्थाने ढकारादेशः भवति। तत्र किं भवति वयं जानीमः। होठः इति सूत्रम् इतः पूर्वमपि अस्माभिः चर्चितमस्ति। होठः इति सूत्रमस्ति। होठः इति सूत्रेण तत्र किं भवति इत्युक्ते एवं गूढ इति भवति। होठः इति सूत्रेण तदनन्तरं ति इति भवति। ति इत्यस्य स्थाने तत्र झषस्तदूर्धूर्धः इति सूत्रेण ठकारादेशः भवति। ठकारादेशः भवति चेत् तत्र गू झषस्तदूर्धूर्धः झषस्तदूर्धूर्धः इति सूत्रम् इतः पूर्वं चर्चितं। ठकारादेशः भवति। ठकारादेशः भवति चेत् पश्यामः कथं भवति इति। गूढ इति भवति, एवं भवति। गूढधि इति भवति। तस्य पुनः ष्टुनाष्टुः इति सन्धिसूत्रं। ष्टुनाष्टुः इति सन्धिसूत्रेण तत्र गू अनन्तरं ध अनन्तरं ष्टुनाष्टुः इति एतद् भवति चेत् तत्र किं भवति? ढि इति भवति। एवं भवति ष्टुनाष्टुः इति। इदानीं किं भवति? ठो ठे लोपः इति अस्ति। ढे परे ढः लोपः इत्युक्ते तत्र प्रथमठकारस्य लोपः भवति। एवं भवति। प्रथमठकारस्य लोपः भवति चेत् ठो ठे लोपः इति अस्ति। तत्र पश्यतु इति तत्र गूढि इति भवति। तस्मात् ढलोपे पूर्व अस्तु, मम किञ्चित् गूह इति अस्ति। एवमस्ति धातु। अहं गूढ इति लिखितवान्। वस्तुतः तत्र दीर्घः अन्ते भवति। अत्र एवं करेक्शन् कुर्वन्तु भवन्तः। गुह धातु अस्ति खलु। गुह धातु अस्ति, गूह न, गुह धातु अस्ति। एवं भवति। एवं भवति। पश्यतु अत्र इदानीं तत्र सूत्रमस्ति ढलोपे पूर्वस्य दीर्घोणः। सन्धिमध्ये भवन्तः पठितवन्तः एतत्। ढलोपे पूर्वस्य दीर्घोणः इति एकं सूत्रं। तेन सूत्रेण अत्र उकारस्य दीर्घः भवति। ढलोपे पूर्वस्य दीर्घोणः इति सूत्रेण तत्र दीर्घः भवति। तदनन्तरं सुप्रत्यये तस्य ऋत्वे विसर्गे गूढिः इति। एवं गूढिः इति शब्दः भवति। एवं तस्य निष्पत्तिः गूढिः इति एवमस्ति। गूहति होठः ढत्वं, झषस्तदूर्धः इति धत्वं, तदनन्तरं पुनः ष्टुनाष्टुः इति ष्टुत्वं,
ठोठे लोपः इति तत्र एकस्य अकारस्य लोपः, ठलोपे पूर्वस्य दीर्घोणः इति सूत्रेण दीर्घः, एवं ऊठिः इति रूपं भवति। एवम् अन्येपि द्रष्टव्याः। अन्ये भिदादिगणे अन्ये धातवः भवन्ति, तेभ्यः एवमेवं तत्र शब्दाः द्रष्टव्याः इति एतस्मिन् गणे। तत्र आरा, हारा, कारा, तारा, धारा इत्यादि अत्र दीर्घत्वं निपात्यते इति उक्तम्। आरा इति शस्त्र्यम् इति वक्तव्यम् इति, आर्तिरन्या। पश्यामः, आरा इत्युक्ते तत्र ऋ धातु, ऋगतौ इति धातु, ऋगतौ इति धातोः निष्पन्नः शब्दः अस्ति एवं। ऋगतौ इति धातोः तत्र षिद्भिदादिभ्यो अङ् इति सूत्रेण अङ् प्रत्ययः भवति, अङ् प्रत्ययः भवति। एकम् उदाहरणं दर्शयामि। ऋ इति अस्ति तत्र, तत्र ऋ धातु दीर्घः अस्ति, मम हस्ते सा एव समस्या अस्ति, दीर्घ ऋकारः नास्ति। ऋ धातु अ इति भवति, ऋ इति धातु अस्ति ऋगतौ, ऋगतौ इति धातु अङ् प्रत्ययः, तत्र अङ् प्रत्ययः भवति गुणनिषेधः भवति, परन्तु वयं जानीमः ऋदृशो अङिगुणः इति सूत्रं पूर्वम् अस्माभिः दृष्टं, ऋदृशो अङिगुणः इति सूत्रं दृष्टं, तेन आधारेण अत्र गुणः भवति। गुणः भवति चेत् अर् इति भवति, आ भवति, अर् आ, तर्हि मिलित्वा अर इति भवति। अर इति भवति चेत् तत्र दीर्घं निपात्यते, वस्तुतः दीर्घविधायकं सूत्रं नास्ति, तदेव अत्र उक्तम्। अत्र एतेषु उदाहरणेषु अत्र दीर्घत्वं निपात्यते इति उक्तं। पश्यतु, अत्र दीर्घत्वं निपात्यते, अत्र दीर्घविधायकसूत्रं नास्ति, दीर्घविधायकसूत्रं नास्ति इति कृत्वा अत्र दीर्घः निपात्यते, आर इति भवति। तस्मात् टाप् प्रत्ययः सवर्णदीर्घे एवं आरा इति भवति, सुप्रत्ययः सुप्रत्ययस्य लोपे आरा इति भवति, एवं तस्य आरा इति शब्दः। एवमेवं हृञ्जधातोः हारा, हृञ्जहरणे इति धातोः तत्रापि दीर्घः निपात्यते। हृञ्जधातोः ऋदृशोर्, सर्वत्र एतत् सर्वं यथापूर्वं हृ भवति चेत् हृधातोः अन्यप्रत्ययः भवति, एतत् सर्वं पुनः अहं न पश्यामि वक्तव्यमिति। हृधातुः अस्ति, हृधातोः एवं हृधातुः अस्ति, हृधातोः आ, अनन्तरं हर् इति भवति गुणः, पूर्वोक्तगुणः ऋदृशो ऋकारान्तधातोः हर्, अनन्तरम् आ, अनन्तरं हर, दीर्घत्वं निपात्यते चेत् हार इति भवति, तस्मात् सुप्रत्ययः टाप् प्रत्ययः भवति चेत् हारा इति भवति, तस्मात् सुप्रत्ययः भवति, सुप्रत्ययस्य लोपे हारा एवं रूपं भवति। एवं तस्य प्रक्रिया यथा पूर्वं सर्वं द्रष्टव्यमस्ति। एवं कृ धातुः अस्ति, कृविक्षेपे इति धातु, कृविक्षेपे इति धातोः तत्र किं भवति, यत् सर्वं तत्र अस्ति, क्षिपप्रेरणे गुहसंवरणे दुधान्यधारणपोषणयोः मिदुर्मेतृहिसासेचनयोः ऋगतौ हृञ्जहरणे क्षिक्षये क्षिनिवासगत्योः तृप्लवनतरणयोः धृञ्जधारणे लिख अक्षरविन्यासे च्युतप्रेरणे पीड अवगाहने कृवप बीजसंताने कृविक्षेपे वसनिवासे मृजुशुद्धौ कृपकृपायाम् इति भिदादिगणः। एते बालमनोरमायाम् एते भिदादिगणपठितधातूनां पूर्णं के धातवः इति अत्र दत्ताः सन्ति। भवन्तः समयानुसारम् एतत् द्रष्टुं शक्नुवन्ति।
एतावत्पर्यन्तं भिदादिगणः अस्ति। एतावत्पर्यन्तं भिदादिगणः अस्ति। भिदिर्विदारणे छिदिर् एते एते तत्र एकः धातुः अस्ति कृ धातु। कृ धातोः कारा इति शब्दः भवति। कृ धातोः कृ प्लवनतरणयोः पश्यतु अत्र कृ प्लवनतरणयोः इति धातु। तद् तृ धातु। तृ धातु प्लवनतरणयोः ततः तारा इति शब्दः भवति। तारा इति शब्दः भवति। तदनन्तरं धृ धातु। धृ धातु अस्ति अत्र। धृ धातु तत्र धृन्यधारणे इति धातु पश्यतु। धृन्यधारणे इति धातोः धारा इति रूपं भवति। धारा इति भवति। अत्र दीर्घत्वं निपात्यते इति उक्तम्। अत्र दीर्घत्वं निपात्यते कारणम् अत्र दीर्घविधायकसूत्रं नास्ति। दीर्घविधायकसूत्रम् अत्र नास्ति। तर्हि दीर्घत्वम् अत्र निपात्यते इति आशयः इति तस्य अर्थः। सर्वत्र सर्वत्र एतद् भवति। तदनन्तरं पुनः अग्रे अङो अर्थेश्च तिङ् इति आर्तिरन्या इति उक्तम्। आरा शस्त्र्यमिति वक्तव्यम् इति उक्तम्। आरा इत्युक्ते तत्र किमस्ति शस्त्र्यम् इति गणसूत्रमस्ति। आरा इति तत्र एक विवरणमस्ति गणसूत्रे। आरा शस्त्र्यम् इति पश्यतु अत्र गणसूत्रमस्ति। आरा शस्त्र्याम् इति अस्ति। इत्युक्ते शस्त्री अर्थः भवति चेत् अङ् आरा इति भवति। अन्यत्र तु न भवति। अन्यत्र तु आर्तिः इति रूपं भवति। आर्तिः इति रूपं भवति ऋ धातोः। शस्त्री यः शस्त्रं गृहीतवान् शस्त्री इत्यर्थः अस्ति चेत् आरा इति भवति। अन्येषु अर्थेषु आर्तिः इति शब्दः भवति इति तावत्। पुनः अग्रे गच्छामः वयं। तत्र पश्यतु रेखा लेखा इति अस्ति। अत्र गुणः निपात्यते। अत्र गुणः अस्ति। किं किम् अस्ति एतद् वयम् अत्र दृष्टवन्तः। एतत् पश्यतु पश्यतु लिखधातु। लिखधातु अक्षरविन्यासे इति लिखधातु। लिखधातोः अर्थः अस्ति अक्षरविन्यासे इति। तत्र रेखा अनन्तरं लेखा। तत्र अनेन सूत्रेण अङ्गप्रत्ययः भवति लिख। लकारस्य स्थाने तत्र रेफादेशः विकल्पेन निपात्यते। अर्थात् धातुः अस्ति लिख। लिख धातुः अस्ति। कः धातुः लिख धातुः अस्ति। लिख धातु। लिख धातोः अङ्गप्रत्ययः। अङ्गप्रत्ययः भवति चेत् तत्र किं भवति एतत् सर्वं निपात्यते। तत्र लिख धातु अङ्गप्रत्ययः तेन सह धातोः उपधायाः गुणः एतदपि निपात्यते इति। तर्हि तत्र किं भवति लेख आ इति भवति। तस्मात् टाप् प्रत्यय इत्यादिकं भूत्वा लेखा इति एकः शब्दः निष्पद्यते। अनन्तरं लिख धातोः लकारस्य स्थाने रेफः अपि निपात्यते विकल्पेन। तर्हि कथं भवति एवमपि रूपमस्ति। एवं पश्यतु रेख आ इति भवति। तस्मात् पुनः टाप् प्रत्ययः भूत्वा तत्र किं भवति रेखा इत्यपि तत्र भवति। तदेव रेखा रेखा लेखा इति तत्र उभयं दत्तमस्ति। रेखा लेखा अत्र गुणः अनन्तरं रेफः एतद्वयं तत्र निपात्यते। विषयद्वयं तत्र निपात्यते इत्यर्थः। चूडा इति शब्दः। चूडा इति शब्दः। चूडा इति क्षुधप्रेरणे इति धातु। सर्वत्र निपातनमस्ति। एतत् सर्वं कथञ्चित् रूपसिद्धिः अस्ति। अर्थात् सूत्राणां द्वारा एतत् न भवति। पश्यतु कथञ्चित् आचार्यः रूपसिद्धिं दर्शयति। अत्र पश्यतु च्युतप्रेरणे इति धातु। अत्र पश्यतु च्युतप्रेरणे। च्युतप्रेरणे इति धातोः एवमस्ति। च्युतप्रेरणे इति धातोः आ भवति।
अङ्गप्रत्ययः अनेन सूत्रेण च्युत आ च्युत आ इति स्थिते तत्र दकारस्य डत्वं चकारस्य डत्वं निपात्यते उकारस्य दीर्घमपि निपात्यते तर्हि किं भवति उकारस्य दीर्घनिपातने चू इति भवति अनन्तरं डकारः अपि निपात्यते तर्हि चूड अचूड इति भवति तस्मात् टाप् एवं चूडा इति शब्दः भवति एवं चूडा इति भवति सुप्रत्ययस्य लोपे चूडा इति शब्दः भवति धारा प्रपात इति वक्तव्यम् इति वार्तिकम् धारा प्रपात इति वक्तव्यम् इति एकं वार्तिकम् अस्ति अत्र पश्यतु धारा प्रपातमिति वक्तव्यम् इति अस्ति प्रपात प्रपातः इत्युक्ते झरना वाटरफॉल तस्मिन् अर्थे अङ् प्रत्ययः भवति धृ धातोः धारा जलप्रपातः इत्यर्थे अङ् प्रत्ययः भवति अन्यत्र न भवति अन्यत्र धृतिः इति शब्दः भवति अन्यत्र धृतिः इति शब्दः भवति धृ धातोः जलप्रपात इत्यर्थे धारा इति तत्र भवति धृ धातु एवं भवति धृ धातोः धारा इत्यर्थे अङ् प्रत्ययः भवति अङ् प्रत्ययः भवति चेत् तत्र ऋदृशो अनि इति गुणः भवति चेत् तत्र धर् इति भवति गुणः भवति चेत् धर् आ इति भवति धर् आ इति स्थिते तत्र पुनः तत्र उभधा दीर्घत्वं निपात्यते उभधा दीर्घत्वं निपात्यते धा इति निपातः तदपि सूत्रं नास्ति तत्र उभधायाः दीर्घनिमित्तं सूत्रं नास्ति तर्हि एवं भवति तस्मात् टाप् प्रत्ययः तर्हि किं भवति एवं भवति धारा इति जलप्रपातः इत्यर्थः जलप्रपातः इत्यर्थः तदनन्तरं मृजा इति अस्ति पश्यतु मृजा इति अस्ति मृजा इत्युक्ते तत्र एवमस्ति मृजु शुद्धौ इति धातु मृजु शुद्धौ इति धातोः एतत् पश्यतु अत्र अस्ति गणे अस्ति मृजु शुद्धौ इति धातु मृजु शुद्धौ इति इदमस्ति अत्र भवन्तः द्रष्टुं शक्नुवन्ति मृजु शुद्धौ इति धातु तस्मात् मृजा इति भवति मृजा इति भवति तदनन्तरम् इतोपि एकं गणे वार्तिकमस्ति गणसूत्रमस्ति क्रपेः सम्प्रसारणम् इति अस्ति क्रप धातोः विषयः कृप कृपायाम् इति अस्ति मूलतः क्रप इति अस्ति क्रप कृपायां गतौ च इति धातु मूलधातु एव अस्ति तत्र क्र इति अस्ति क्र अनन्तरं प इति धातु अस्ति क्रप इति धातु अस्ति क्रप कृपायां गतौ च इति धातु क्रप कृपायां गतौ च इति धातु पाठे तस्मात् अङ् प्रत्ययः अनेन गणसूत्रेण क्रपेः वार्तिकेन अनेन वार्तिकेन क्रपेः सम्प्रसारणं च इति वार्तिकनियमानुसारं तत्र सम्प्रसारणं भवति चेत् कृ इति भवति कृ आ प कृप अस्ति खलु कृप इति भवति क्रप इति अस्ति क्रप आ इदानीं कृप इति भवति एवं भवति कृप इति भवति तस्मात् टाप् प्रत्ययः कृपा इति भवति अयं विषयः किञ्चित् दीर्घः विषयः किञ्चित् पेशेन्स् आवश्यकम् एतस्य अध्ययनाय एतद् बहु सरलतया न भवति एतादृशविषयाणाम् अध्ययनाय
बहु सहिष्णुता इति पेशेन्स् इति बहु अनिवार्यमस्ति बहु क्षमया दृष्ट्वा पठनीयम् इति विषयः कारणम् एतद् महता प्रयत्नेन इदम् एकं सूत्रम् अद्य समाप्तम् कारणम् अत्र बहु विषयाः दीर्घाः विषयाः एतावत्पर्यन्तम् एतस्य चर्चा विषयः अस्ति एवं चिद्भिदादिभ्यो अङ् इति सूत्रम् अत्र तस्य सूत्रस्य विवरणं समाप्तम् अग्रिमसूत्रं वयं श्वः पश्यामः शान्तिमन्त्रेण अलङ्कुर्मः सर्वे भवन्तु निरामया